सारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। भृन्यधातुः लुट् लकारः तास् डा इति भवेत्। अधुना किं स्यात्? अत्र इडागमः नास्ति, धातोः अनुदात्तत्वात् अनिट्टं वर्तते, किन्तु अस्य आर्धधातुकत्वात् गुणो भवेत्। भर् सार्वधातुकार्धधातुकयोः उरण्रपरः भर् तास् डा। अत्र डित्वसामर्थ्यात् अभस्यापि टेः लोपो भवेत्। भर्ता भर्ता इति भवेत्। अयं भर्ता अन्यः पतिः इत्यर्थे भर्तृशब्दः वर्तते। ऋकारान्तः भर्तृशब्दो वर्तते। भृन्य तृच्च तत्तु अन्यत्। अयं भर्ता अन्यः तिङन्तम्। भर्ता भर्तारौ भर्तारः भर्तासि भर्तास्थः भर्तास्थ भर्तास्मि भर्तास्वः भर्तास्मः इति परस्मैपदेषु रूपाणि। आत्मनेपदे किं स्यात्? प्रथमपुरुषः समानः भर्ता भर्तारौ भर्तारः इति। मध्यमपुरुषः भर्तासे भर्तासाथे भर्ताद्वे भर्ताहे भर्तास्वहे भर्तास्महे इति। लृट् लकारः तत्र स्य प्रत्ययः भवेत्। तत्र सूत्रं वर्तते ऋद्धनोः स्ये इति। ऋदन्तात् परस्य हन्तेश्च परस्य स्यस्य इट् स्यात् इति। तत्र धातोः अनिट्त्वेपि स्यस्य इट् भवेत् धातोः ऋदन्तत्वात्। तस्मात् ऋद्धनोः स्ये इति। इन निषेधः प्राप्तः। कथम्? एका च उपदेशेनुदात्तादिति इट् निषेधः प्राप्तः, किन्तु तस्य अपवादो वर्तते ऋद्धनोः स्ये इति। आर्धधातुकगुणः भरिष्यति इति स्यात्। मूर्धन्यादेशः भरिष्यति इति। भरिष्यति भरिष्यतः भरिष्यन्ति भरिष्यसि भरिष्यथः भरिष्यथ भरिष्यामि भरिष्यावः भरिष्यामः। आत्मनेपदे सरलं भरिष्यते भरिष्येते भरिष्यन्ते भरिष्यसे भरिष्येथे भरिष्यध्वे
भरिष्ये भरिष्यावहे भरिष्यामहे इति लोट् लकारः सरलं भरतु भरतां भरन्तु भरतु भरतात् भरतां भरन्तु एवं आत्मनेपदे भरतां भरेतां भरन्ताम् एवं स्यात् भरस्व भरेथां भरध्वं भरै भरावहै भरामहै इति विधिलिङ्गलकारः विधिलिङ्ग भरेत् भरे लङ् लङ् अभरत् सरलम् अभरत् अभरताम् अभरन् अभरः अभरतम् अभरत अभरम् अभराव अभराम इति आत्मनेपदे अभरत अभरेताम् अभरन्त अभरन् अभरन् इति स्यात् न अभरन्त अभरत अभरेताम् अभरन्त अभरन्त इति स्यात् अभरन्त अभरथाः अभरेथाम् अभरध्वम् अभरावहि अभरामहि विधिलिङ् भरेत् भरेतां भरेयुः इति स्यात् आत्मनेपदे भरेत भरेयातां भरेरन् इति सरलं किन्तु आशीर्लिङ्गि विशेषो वर्तते तत्र रिङ्-शयग्लिङ्षु नंबर 28 यी ऋतः अकृत् सार्वधातुकयोः इत्यस्मात् असार्वधातुके इत्येव अनुवर्तते तत्र कृत् इत्यंशः अत्र न अपेक्षितः अकृत् सार्वधातुकयोः तत्र कृत् इति अवयवः इति भागः अत्र न अपेक्षितः किन्तु असार्वधातुके अयमंशः अत्र अपेक्षितो वर्तते असार्वधातुके सार्वधातुके इत्यस्य आर्धधातुके इति अर्थः भवेत् असार्वधातुके इत्यनेन आर्धधातुके इत्येव विवक्षितं भवति नाम अत्र असार्वधातुके इत्ययं लिङ् इत्यस्य विशेषणम् असार्वधातुके लिङ्गी इति भवेत् यदि लिङ् असार्वधातुकं भवति तर्हि किं स्यात् आर्धधातुकं भवेत् अङ्गस्य ऋतः इत्ययम् अङ्गस्य इत्यस्य विशेषणं ऋतः अङ्गस्य तदन्तविधिः ऋदन्तस्य अङ्गस्य ऋदन्तस्य अङ्गस्य रिङ् आदेशः श यक् लिङ् शः च यक् च लिङ् च शयग्लिङ्गः तेषु शयग्लिङ्षु इति सप्तम्यन्तम् अत्र लिङ् इत्यस्य द्वौ विशेषणौ स्तः द्वे विशेषणे स्तः यी असार्वधातुके इति
एतौ उभौ अपि लिङ् इत्यस्य एव विशेषणे भवतः, न तु श यक् इत्यनयोः। तस्मात् अस्य समासस्य विश्लेषं कृत्वा अन्वयः करणीयः। शः च यक् च लिङ् च इत्यस्ति। अहं पृथक् पृथक् लिखामि। शे परे नाम श इति प्रत्ययः, शः। दिवादिभ्यः शः, तत्र शः इति प्रत्ययः वर्तते। न दिवादिभ्यः, तुदादिभ्यः शः इति, तत्र शः इति प्रत्ययः। शे परे, यकि परे, यक् इति अन्यः प्रत्ययः। यकि परे, यकि परे भावकर्मणोः सार्वधातुके परे यक् प्रत्ययो भवति, तस्मादेव क्रियते, तत्र यक् प्रत्ययः वर्तते। लिङ् इति अन्यः भागः, लिङि इति स्यात्, सप्तम्यन्तं लिङि इति। किन्तु तस्य विशेषणे स्तः यि लिङि, यि इति लिङि इत्यस्य विशेषणं। तस्य यि इत्यस्य सप्तम्यन्तत्वात् तदादिविधिर्भवेत्। यि नाम यकारः, यकारस्य सप्तमी विभक्तिः। किन्तु यकारः एव लिङ् न भवेत्, यकारादिः, यकारादौ लिङि परे इति भवेत्। अन्यः अपि अन्यद् विशेषणमपि वर्तते, असार्वधातुके इति। तत्र किं भवेत्, असार्वधातुके यकारादौ लिङि परे इति। असार्वधातुके नाम आर्धधातुके, यकारादौ इति आदौ लिखामि। यादौ नाम यकारादौ आर्धधातुके लिङि परे, यादौ आर्धधातुके लिङि परे इति। ऋदन्तस्य अङ्गस्य रिङ् आदेशः, ऋकारान्तस्य अङ्गस्य रिङ् आदेशो भवेत्। रिङ् इत्ययम् आदेशः ऋकारान्तस्य अङ्गस्य कुत्र भवेत्? सर्वस्य ऋकारान्तस्य अङ्गस्य स्थाने भवेद्वा अन्त्यस्य स्थाने भवेद्वा? कथम्? अत्र अलोन्त्यस्य इत्यस्ति, अलोन्त्यस्य इति सूत्रं वर्तते। तस्मात् आदेशः प्रायः षष्ठीनिर्दिष्टस्य अन्त्यस्य स्थाने भवेत् इति अलोन्त्यस्य इति परिभाषा। किन्तु तत्र अपवादः वर्तते, अनेकाल्शित् सर्वस्य इति। अयम् अनेकाल् वा न वा? रिङ् इत्ययम् अनेकाल् वा? तत्र नकारः स्तु इत्, किन्तु रेफः वर्तते, इकारः वर्तते, अनेकाल्त्वं वर्तते। तस्मात् अनेकाल्शित् सर्वस्य इति सर्वस्य स्थाने, सर्वस्यापि ऋकारान्तस्य अङ्गस्य स्थाने अयम् आदेशः भवेदिति प्राप्तः। किन्तु तस्यापि कश्चन अपवादो वर्तते। सः कः? ङिच्च इति। यदि ङित् भवेत्, यदि आदेशः ङित् भवेत्, तर्हि अनेकाल् अपि अन्त्यस्यैव स्थाने भवेदिति।
अत्रापि ङित्वं वर्तते। रिङ् इत्यस्य ङित्वं वर्तते। ङित्वात् अनेकाल् अपि अन्त्यस्यैव स्थाने भवेत्। तदेव अत्र ङित्वकरणस्य प्रयोजनं। यस्मादत्र ङिद् ङकारः इद् वर्तते तस्मात् अन्त्यस्यैव स्थाने भवति। तस्माद् अन्त्यस्य इति योजनीयम्। अन्त्यस्य स्थाने अयम् अन्त्यस्य इत्यंशः कथं प्राप्यते इति चेत् ङित्वात् प्राप्यते। ऋदन्तस्य अङ्गस्य अन्त्यस्य स्थाने रिङ् आदेशः कदा भवेत्? शे परे भवेत्। यदि शः प्रत्ययः, शः इति कश्चन विकरणप्रत्ययो वर्तते, तुदादिभ्यः शः इति, तुदति, तत्र शः प्रत्ययो भवति। तत्र शप् न भवेत्, शः भवेत्। शप् प्रत्ययस्य अपवादः शः इति। अपरं यकि परे, यकि प्रत्यये परे यक् प्रत्ययः यदि परो वर्तते, कर्मणि भावे वा यक् प्रत्ययो भवति धातोः। सार्वधातुके यक्, तत्र यक् प्रत्ययो वर्तते। यथा कृ यक् ते इति भवेत्। तत्रापि रिङ् आदेशो भवेत्। अपरञ्च यादौ आर्धधातुके परे अपि, यादौ आर्धधातुके लिङि परे, यादौ आर्धधातुके लिङि परे अपि रिङ् आदेशो भवेत्। शेयकी यादावार्धधातुके लिङि च ऋतो रिङ् आदेशः स्यात्। शे परे यकि परे यादौ आर्धधातुके लिङि च परे ऋतो रिङ् आदेशः स्यात्। इच्च इति यासुट् आगमो भवति। अस्माभिः आशीर्लिङ् परस्मैपदं विचार्यते। यास् त इत्यस्ति, परस्मैपदे एवं न भवेत्, इदम् आत्मनेपदं। विधिलिङि एवं न भवेत्, इदम् अयम् आशीर्लिङ्। आशीर्लिङ् परस्मैपदम्। अत्र किं भवति इति चेत्, अधुना एतत् सर्वं मिलित्वा आर्धधातुकं भवति। अयं तु अस्य आदेशः न आगमः। अयं तु आगमः, आगमस्तु प्रत्ययस्यैव अंशः भवति। तस्मात् इदं सर्वं मिलित्वा यकारादिः आर्धधातुकं भवति। लिङ् अपि, अयं तु लिङ् एव। यादौ आर्धधातुके लिङि इत्यंशः अत्र समन्वेति। तस्मात् भृ इत्यस्य स्थाने रिङ् आदेशो भवेत्। भृ इत्यस्य अन्त्यस्य स्थाने रिङ् आदेशो भवेत्। भ ऋ इत्यस्ति, ऋ इत्यस्य स्थाने रिङ्, रि यास् त। भ्रियात्, भ्रियात् इति भवेत्।
भ्रियात् भ्रियास्तां भ्रियासुः भ्रियाः भ्रियास्तं भ्रियास्त भ्रियासं भ्रियास्व भ्रियास्म इति रूपाणि भवेयुः। अत्र अत्र अकृत् सार्वधातुकयोः दीर्घः इति दीर्घं भवेद्वा न वा इकारस्य दीर्घादेशो भवेद्वा न वा इति प्रश्नः भवेत्। अत्र यकारादिः आर्धधातुकं वर्तते, यकारादि आर्धधातुकं वर्तते, नाम तत्र सार्वधातुकं नास्ति इत्यर्थः, आर्धधातुकमेव वर्तते। आर्धधातुके यकारादौ आर्धधातुके परे अङ्गस्य इगन्तस्य अङ्गस्य दीर्घो भवेदिति सूत्रं वर्तते। अकृत् सार्वधातुकयोः दीर्घः पठतु। अकृत् सार्वधातुकयोर्दीर्घः तस्य अर्थः कः? अजन्ताङ्गस्य यादौ प्रत्यये न तु कृत्स्वार्धधातुकयोः कृत् सार्वधातुकयोः। अकृत् सार्वधातुकयोः दीर्घः अजन्ताङ्गस्य दीर्घः भवेत् यादौ प्रत्यये परे, न तु कृत् अत्र तु प्राप्तः, अत्र दीर्घः प्राप्तः। अजन्तः अजन्तम् अङ्गं वर्तते, यकारादिः प्रत्ययोऽपि वर्तते। यकारादिः प्रत्ययः कृत् अपि न सार्वधातुकम् अपि न, तस्मात् दीर्घः प्राप्तः। किन्तु सः प्राप्तोऽपि दीर्घः न भवति, तस्य हेतुः अत्रोच्यते। तस्य किमर्थं दीर्घः तस्मात् दीर्घो न भवेदिति अत्र लघुकौमुद्याम् उच्यते। रीङि प्रकृते रिङ् विधान सामर्थ्यात् दीर्घो न। रीङि प्रकृते रिङ् विधान सामर्थ्यात् दीर्घो न भवति। तत्र अष्टाध्याय्यां पश्यतु। रीङ् ऋतः इति सूत्रं वर्तते। रीङ् ऋतः इति यदि पाणिनिना अत्र दीर्घादेशः इष्यते तर्हि रीङ् अत्र रीङ् प्रकृतं वर्तते। प्रकृतं नाम अस्मिन्नेव सन्दर्भे रीङ् वर्तते। यदि पाणिनिना अत्र दीर्घो विवक्षितः तर्हि रीङ् विहाय पुनः रीङ् ग्रहणस्य आवश्यकता नासीत्। सूत्रम् एवमेव कर्तुं शक्येत। रीङ् ऋतः शयग्लिङ्षु इति। शयग्लिङ्षु परेपि रिङ् एव भवेत्, न रीङ् एव भवेत् इति वक्तुं शक्येत। तदा किं भवति? तदा लाभः वर्तते। को लाभः? तत्र लाघवं वर्तते। रीङ् इति अधिकं पदं तत्र न प्रवेशनीयं भवति। तदा सूत्रेषु एवं वर्तते, यदि अर्धमात्रायाः अपि लाघवं वर्तते चेत् सूत्रकारस्य अर्धमात्रालाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इत्युच्यते। तस्मात् अत्र यदि दीर्घः इष्यते
दीर्घः इष्टः तर्हि रीङ् एव विधातुं शक्येत। यद् रीङ् पूर्वं वर्तते तदेव अनुवर्त्य रीङ् एव विधातुं शक्येत शयग्लिङ्षु इति। किन्तु रीङ् विहाय रिङ् इति अपरः आदेशः अत्र गृहीतः। अस्मात् सामर्थ्यादेवम् अवगम्यते यत् पाणिनिः अत्र दीर्घादेशं न इच्छति इति। दीर्घादेशः अत्र न इष्यते इत्यवगन्तुं शक्यते। रिङ् विधानसामर्थ्यादिति। रीङि प्रकृते नाम यस्मात् एतस्मात् पूर्वं रीङ् वर्तते तदेव अनुवर्तयितुं शक्यते। तथापि रिङ् विधानसामर्थ्यात् यस्मात् तथापि रिङ् विधानं कृतं तस्मात् दीर्घो न। तस्मादत्र दीर्घादेशो न भवति। यद्यपि अकृत्सार्वधातुकयोर्दीर्घः इति प्राप्तः तथापि रिङ् विधानसामर्थ्यादेव दीर्घः न भवति इति ज्ञातुं शक्यते। दीर्घो निषिद्धः इति ज्ञातुं शक्यते। तस्मात् भ्रियात् इति स्यात्। भ्रियात् भ्रियासु इति परस्मैपदे रूपाणि स्युः। आत्मनेपदे तत्र अन्यत् सूत्रं वर्तते। उश्च उहु च। झल् लिङ् स्विचौ लिङ् स्विचौ आत्मनेपदेषु कित्। झल् इत्ययं लिङ् स्विचौ इत्यस्य विशेषणं। किन्तु लिङ् वा स्विच् वा झल् एव न भवति। तस्मात् तदादिविधिः झलादि लिङ् स्विचौ इति। उहु नाम उहु इति ऋ इत्यस्य पञ्चम्यन्तं। ऋ इत्यस्य यथा पितृ इति शब्दस्य पञ्चम्यन्तं किं भवेत्? पितुः इति भवति। तथैव ऋ इत्यस्य पञ्चम्यन्तं उहु इति भवेत्। उहु नाम ऋवर्णात् इति भवति। ऋवर्णात् परौ झल् लिङ् स्विच् झलादि लिङ् स्विचौ लिङ् स्विचौ कित् कितौ। अत्र द्विवचनं वर्तते तस्मादत्रापि द्विवचनम्। आत्मनेपदेषु आत्मनेपदे विषये इत्यर्थः। तत्र लिङ् एव भवेत्, लिङ्गादेशः एव। किन्तु सिच् आत्मनेपदं न भवति। किन्तु सिचः परः
यदि आत्मनेपदं वर्तते तदा एवं भवति। उहु च आदौ संधिं कृत्वा पठनीयं, परं संधिं विच्छिद्य पठनीयम्। उश्च उहु च इति। ऋवर्णात् परौ झलादि लिङ्सिचौ कितौ स्तः तङि। तङि नाम आत्मनेपदे इत्यर्थः। आत्मनेपदं कस्य संज्ञा आत्मनेपदम् इति? तङानाम् आत्मनेपदं। तङ आनौ, आनौ नाम शानच्च कानच्च, एतेषाम् आत्मनेपदम् इति संज्ञा वर्तते। किन्तु अत्र शानच्च कानच्च प्रत्ययौ अत्र सूत्रस्य विषयौ न स्तः, तस्मात् तङ् इत्येव अपेक्षितम्। ऋवर्णात् परौ झलादि लिङ्सिचौ, यदि लिङ् सिच् उभावपि झलादि स्तः, अत्र तु सिच् तु झलादिः एव वर्तते, तस्मात् किमर्थं विशेषणं झलादिः सिच् इति? सिच् तु सकारादिः, सकारस्तु झल् एव, तस्मात् सिच् सर्वदा झलादिरेव भवेत्। कस्मात् झलादिः सिच् इति विशेषणम्? अनेन विशेषणेन किं व्यावर्त्यते इति चेत् कदाचित् न परस्मैपदं न, अत्र इडागमः स्यात्। यदि सिचः इडागमो वर्तते तदा सः सिच् झलादिर्न तिष्ठेत्, अजादिर्भवेत्। तस्मात् सिचः अपि झलादिः सिच् इति विशेषणम् अपेक्षितं वर्तते। कदाचित् सिच् झलादिरपि न स्यात्। लिङ्सिचौ कितौ स्तः तङि। आत्मनेपदं सियुट्, लिङ्गः सियुट् इति सियुट् आगमः। सिय त इति, अत्र इडागमः नास्ति, इडागमस्य निषेधो वर्तते, एका च उपदेशेन दात्तादिति। तस्मात् अयं लिङ् झलादिः वर्तते, सकारादिः। आत्मनेपदम् अपि वर्तते, झलादिः लिङ् आत्मनेपदम्। तस्मात् ऋवर्णान्तात् परस्य अस्य झलादेः लिङ्गः कित्वं भवति। अयं लिङ् कित्। कित्वात् किं स्यात्? अत्र आर्धधातुकगुणो न भवेत्। यदि अस्य कित्वं नास्ति तर्हि किं भवेत्? सार्वधातुकार्धधातुकयोः इति अस्य गुणः भवेत्, किन्तु अधुना तथा न भवेत्। कित्वात् गुणाभावः। कङिति च इति सार्वधातुकार्धधातुकयोः इति गुणः निषिध्यते। इति उश्च उश्च इति लिङ्गः कित्वं। तस्मात् किमिति च इति गुणाभावः।
तस्मात् भृशी भृ तत्र यकारस्य लोपो व्योर्वलि इति लोपो भवेत्। लोपो तस्मात् पूर्वं सुट्तिथोः इति सुडागमः, लोपो व्योर्वलि इति यकारस्य लोपः, भृ सीस्त सीस्त ष्टुत्वं द्वयोरपि ष्टुत्वं अस्यापि तकारस्यापि ष्टुत्वं भवेत्। भृ न ष्टुत्वं न अस्य किं भवेत् मूर्धन्यादेशः मूर्धन्यादेशः भृशीष्ट इति भवेत्। भृशीष्ट भृशीयास्तां भृशीरन् भृशीष्ठाः भृशीयास्थां भृशीध्वम् इति भवेत्। तत्र भृ इति इणन्त इण् अन्तम् अङ्गं वर्तते, शीध्वम् इत्यस्ति। इणशीध्वं लुङ्लिटां धोङ्गात् इति तत्र धस्य ढकारादेशो भवति, भृशीध्वम् इति स्यात्। वही भृशीमहि एवं लुङ्लकारः परस्मैपदे किं रूपं स्यात्? स्थाने ति इतश्च इति तकारस्य लोपः, भृ चिलि चिलेः स्थाने सिच्, तत्र अस्ति सिचो प्रक्ते इति ईट्, अधुना अत्र सिच् वर्तते। सिचि वृद्धिः परस्मैपदेषु इति वृद्धिः, इगन्ताङ्गस्य वृद्धिः भवेत् परस्मैपदे, सिचि परे परस्मैपदेषु। अत्र परस्मैपदं वर्तते, तस्मात् सिचि वृद्धिः परस्मैपदेषु। सिचि वृद्धिः उरण्ड्रपरः, भार इति भवेत्, भार सीत्। अडागमः अभार सीत्, मूर्धन्यादेशः अभार्षीत् इति भवेत्। अभार्षीत् अभार्षीत् सर्वत्रापि वृद्धिर्भवेत्। अभार्ष्टां द्विवचनम् अभार्ष्टाम् इति, बहुवचनम् अभार्षुः इति, अभार्षुः। अभार्षीः अभार्ष्टम् अभार्ष्ट अभार्षम् अभार्ष्व अभार्ष्म। लुङ् आत्मनेपदं तत्र किञ्चित् सूत्रं वर्तते। ह्रस्वादङ्स्वात् अङ्गात्, ह्रस्वाद् इति, ह्रस्वाद् अङ्गात्।
Number 8227. झलि सस्य लोपः पर्याप्तम्। ह्रस्वादङ्गात् परस्य सस्य, अत्र सस्य इत्यनेन सिचः सस्य, सिचः सस्य, सिचः इति अनुवृत्तिर्नास्ति, किन्तु अस्माभिरवगन्तव्यम्। सिचः सस्य लोपः। झलि परे, झलि परे, सिचो लोपो झलि, ह्रस्वात् अंगात् परस्य सिचः लोपः। सिचः सकारस्य नाम सिचः एव, सिच सकारः एव, तस्य लोपो भवति झलि परे। सिच किङि त्रिच इति निषिध्यते। तस्मादत्र ह्रस्वः अङ्गः, ह्रस्वम् अङ्गं तिष्ठति, अङ्गस्य ह्रस्वान्तत्वं तिष्ठति। यदि गुणः स्यात् ह्रस्वान्तत्वं न स्यात्, किन्तु गुणाभावादेव ह्रस्वान्तत्वं तथैव तिष्ठति। तस्मात् ह्रस्वादङ्गात् परस्य सस्य लोपो भवति झलि परे। अत्र झल् परे वर्तते, सकारादुत्तरत्र झल् वर्तते, तस्य सकारस्य भृत इति स्यात्। अडागमः अभृत, अभृत, अभृशाताम् अभृशत, अन्यत्र न भवेत्, तत्र तु झल् नास्ति विवचने। अभृशाताम् अभृशत, अभृथाः तत्रापि भवेत्, अभृथाः झल् वर्तते। अभृशाथाम् तत्र बहुवचने किं भवेत्, तत्रापि झल् वर्तते, किन्तु तत्र अभृध्वम् इति, अभृ सकारः ध्वम्, ध्वम् इत्यत्र धकारः झल्, तस्मात् तत्र सस्य लोपो भवेत्। किन्तु तत्र इन् अन्तम् अङ्गं वर्तते, इन् अन्तादङ्गात् परः लुङ् वर्तते। इन् अन्तादङ्गात् परस्य लुङः किं भवेत्, धस्य ढकारः मूर्धन्यादेशो भवेत्। तस्मात् अभृढ्वम् इति स्यात्, अभृढ्वम्। अभृषि अभृष्वहि अभृष्महि, अभृषि अभृष्वहि अभृष्महि। लृङ्लकारः सरलः, तत्रापि रुद्धनोः स्ये इति इडागमः स्यात्। अभरिष्यत्
अभरिष्यताम् अभरिष्यन् इति परस्मैपदे रूपाणि, आत्मनेपदे अभरिष्यत अभरिष्येताम् अभरिष्यन्त इति आत्मनेपदे रूपाणि। एवं भृधातुः अपरं हृण्यहरणे धातुः। हृण्यहरणे अयं तो प्रायः भृण्यधातुवत् एव, प्रायः क्वचित् क्वचित् विशेषो भवेत्। तत्र लिटि विशेषो वर्तते। लिटि विशेषो नाम अस्य अनुदात्तत्वं वर्तते, किन्तु तत्र भृन्यधातुः क्रादिषु पठितं वर्तते। कृ सृ भृ वृ स्तु दृ सृ लिटि इति क्रादिषु पठितं वर्तते। तस्मात् तस्य लिटि अपि अनिट्त्वं तिष्ठति, किन्तु अस्य तथा न भवेत्। अस्य लिटि इट्त्वं भवेत्, क्रादिनियमात् इट् भवेत्, किन्तु तत्रापि थलि इड् भवेद्वा न वा इति विचार्यमाणे थलि इट् न भवेत्। किमर्थम् इट् न भवेत्? यस्मादयं धातुः अनुदात्तः, तस्मात् तासि अनिट्, तासि अनिट्त्वात् थलि अपि अनिडेव भवेत्। अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे अत्वतः इति सूत्रे वर्तते। तासि अनिट्त्वात् थलि अपि अनिट्त्वं प्राप्तम्। किन्तु ऋतो भारद्वाजस्य इति भारद्वाजनियमः वर्तते। तत्र किमुक्तं? यदि धातुः ऋकारान्तः तासि अनिट् थलि अनिट्, तर्हि भारद्वाजमतेन अपि तस्य अनित्वम् एव भवति इति। तस्मात् पाणिनीयपक्षेपि भारद्वाजपक्षेपि अस्य थलि अनित्वं तिष्ठति इति कृत्वा थलि अयं धातुः अनिडेव स्यात्। यस्मादयं धातुः ऋकारान्तः, तस्मात् भारद्वाजनियमेनापि अनित्वमेव स्यात्। अन्येषां धातूनां क्वचित् विकल्पः दृष्टः। भारद्वाजमतेन इट् आसीत्, अन्येषां मतेन अनिड् आसीत् कश्चन धातुः। किन्तु अयं धातुः तथा न भवति। अत्र भारद्वाजनियमेनापि थलि अनिडेव तिष्ठति। अन्यत्र लिटि इट् भवति। अस्य लिटि अन्यत्र इट् भवति, किन्तु थलि इट् न भवति। तत्तु विचार्य अवगन्तव्यं भवद्भिः। अहम् आधिक्येन न वदामि, सर्वं पाठितमेव, सर्वं विचारितं वर्तते। अयमेव अत्र विशेषः। अन्यत् सर्वं भृधातुवदेव। भृधातोः अस्य च समानानि वर्तन्ते अन्यानि कार्याणि। हरति हरते इति स्यात्। जहार इति लिट्, जहार जह्रतुः जह्रुः, जहर्थ जह्रथुः जह्र, जहार जहर जह्रिव जह्रिम इति स्यात्। तत्र इट् स्यात्। जह्रिव जह्रिम तत्र इट् भवति। आत्मनेपदेषु जह्रे जह्राते जह्रिरे, जह्रिषे इति स्यात्। जह्रिषे तत्र इट् भवति। जह्रिषे इति भवेत्, इट् भवति। जह्रिषे जह्राथे जह्रिड्वे तत्रापि इड् वर्तते। जह्रिड्वे जह्रिद्वे तत्र विकल्पः, तत्र विकल्पो भवति। रेफः इन्
रेफादूर्ध्वम् इड् वर्तते, इनः परः इट्, इटः परः लिट्, तस्य धकारस्य विकल्पेन ढकारादेशो भवेत् विभाषेटः इति। जह्रे जह्रिवहे जह्रिमहे तत्रापि इडागमो भवति। जहार हरति हरते जहार जहर्थ जह्रुव जह्रुम जह्रे जह्रिषे हर्ता इति लुट् लकारः, हर्ता हर्तारौ इत्यादयः। हरिष्यति हरिष्यते इति लृट्, तत्रापि इड् भवति, ऋद्धनोः स्ये इति इड् भवति तत्र। हरतु हरताम्, परस्मैपदे हरतु लोट् लकारः, आत्मनेपदे हरताम् इति भवेत्। लङ् लकारः अहरत्, अहरताम् अहरन्, आत्मनेपदे अहरत अहरेताम् अहरन्त इति स्युः। विधिलिङ् हरेत् हरेत, आत्मनेपदे ह्रियात् इति भवेत्, तत्रापि रिङ् आदेशः, रिङ्-शयग्लिङ्षु इति ऋकारान्तस्य अङ्गस्य रिङ् आदेशो भवेत्, ह्रियात् इति। हृषीष्ट तदपि भृधातुवदेव, हृषीष्ट हृषीयास्तां हृषीरन् इति आशीर्लिङ् आत्मनेपदम्। लुङ्लकारः अहार्षीत् इति वृद्धिः, शुचिवृद्धिः परस्मैपदेषु इति। आत्मनेपदे अहृत, तत्रापि कित्वं भवेत्, ह्रस्वादङ्गात् इति सिचः कित्वं भवेत्, तस्मात् तत्र वृद्धिर्गुणः नास्ति, गुणाभावो वर्तते। उश्च इति कित्वं, परं च ह्रस्वादङ्गादिति लोपः। अहरिष्यत् अहरिष्यत, अत्रापि इडागमः भवेत्, ऋद्धनोः स्ये इति, अयमेव विशेषः। अधुना हृण्यधातोः चत्वारः अर्थाः वर्तन्ते। हृण्यधातो हृण्यहरणे इत्येव धातुपाठे पठितं वर्तते, हृण्यहरणे इति। किन्तु हरणं नाम किम्? हरणम् इत्यस्य एव चत्वारः अर्थाः वर्तन्ते। प्रथमः प्रापणं, हरति, भारं हरति इत्युच्यते चेत् भारं प्रापयति इत्यर्थः, एकस्मात् स्थानात् अन्यत् स्थानं प्रापयति, अयमेव हरणस्य अर्थः, भारं हरति इति। अपरं स्वीकरणं, स्वीकृतिः, कश्चन हरति, भागं हरति, अंशं हरति इति चेत् स्वीकरोति इत्यपि अर्थः वर्तते। अन्नं हरति नाम अन्नं स्वीकरोति इत्यर्थः। स्तेयः, स्तेयं नाम स्टीलिंग, स्टेल्थ, कदियु, चौर्यं, चोरयति, हरति, अपहरति इति तु अन्यत्, उपसर्गपूर्वकम् अपि तस्य अयम् अर्थः वर्तते, किन्तु हरति इत्यस्य एव हृण्यधातोरेव अयम् अर्थः वर्तते, हरति। यथा धनं हरति नाम धनं चोरयति इत्यर्थः। चतुर्थः अर्थः नाशयति इत्यर्थः, हरणम् इत्यस्य नाशनम् इत्यपि अर्थो वर्तते। यथा वैद्यो रोगं हरति, वैद्यः हरिर्हरति पापानि, दुष्टचित्तैरपि स्मृतः, अनिच्छयापि संस्पृष्टः
दहत्येव हि पावकः इति इति श्लोकः वर्तते। हरिर्हरति पापानि, हरति नाम नाशयति इत्यर्थः, पापं हरति नाम पापं हरति इत्यर्थः। एवं चत्वारः अर्थाः वर्तन्ते। उपसर्गयोगे अस्य अन्येऽप्यर्थाः वर्तन्ते, यथा प्र उपसर्गपूर्वकः हृण्यधातुः, ताडयति, प्रहारः, अन्ये अर्थाः द्रष्टुं शक्यन्ते। अस्तु। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।